हनुमत्कवचम् अस्य श्रीहनुमत्कवचस्तोत्रमहामन्त्रस्य वसिष्ठऋषि अनुष्टुप् छन्दः। श्रीहनुमान् देवता मारुतात्मज इति बीजम् अञ्जनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत्प्रसाद सिद्ध्यर्थे जपे विनियोगः। उल्लङ्घ्य सिन्धोः सलिलम् यशोकवह्निम् जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तम् प्राञ्जलिराञ्जनेयम्। मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम्। वातात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शिरसा नमामि। उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम्। श्रीरामहृदयानन्दम् भक्तकल्पमहीरोहम् अभयम् वरदम् दोर्भ्याम् कलये मारुतात्मजम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम राम वानने। पादौ वायुसुतः पातु रामदूतस्तदङ्गुली गुल्फौ हरीश्वर पातु जङ्घे चार्णवलङ्घनः। जानुनि मारुतिः पातु पात्वसुरान्तकः गुह्यम् वज्रतनु पातु जघनं तु जगद्धितः। आञ्जनेयः कटिम् पातु नाभिं सौमित्रिजीवनः। उदरम् पातु हृद्गेः हृदयम् च महाबलः। वक्षो बालायुधः पातु स्तनौ चामितविक्रमः। पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत्। करावक्षजयी पातु हनुमांश्च तदङ्गुलीः। पृष्ठम् भविष्यद्ब्रह्मा च स्कन्धो मतिमताम्बरः। कण्ठम् पातु कपिश्रेष्ठो मुखम् रावणदर्पः। वक्त्रम् च वक्तृप्रवरो नेत्रे देवगणस्तुतः। ब्रह्मास्त्रसन्मानकरो ध्रुवौ मे पातु सर्वदा। कामरूपः कपोले मे फालम् वज्रनखोऽवतु। शिरो मे पातु सततम् जानकी शोकनाशनः। श्रीराम भक्तप्रवरः पातु सर्वकलेवरम्। मामग्नि पातु सर्वज्ञा पातु रात्रौ महायशः। विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा। ब्रह्मादिदेवता दत्तवरः पातु निरन्तरम्। य इदम् कवचम् नित्यम् पठेच्च शृणुयान्नरः। दीर्घमायुर्वाप्नोति बलम् दृष्टिम् च विन्दति। पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः। स्थिराम् सुकीर्तिमारोग्यम् लभते शाश्वतम् सुखम्। उल्लङ्घ्य सिन्धोः सलिलम् यशोकवह्निम् जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तम् प्राञ्जलिराञ्जनेयम्। मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम्। वातात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शिरसा नमामि। उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम्। श्रीरामहृदयानन्दम् भक्तकल्पमहीरोहम् अभयम् वरदम् दोर्भ्याम् कलये मारुतात्मजम्। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम राम वानने। पादौ वायुसुतः
पातु रामदूतस्तदङ्गुली गुल्फो हरीश्वर पातु जङ्घे चार्णवलङ्घनः जानुनि मारुति पातु पात्वसुरान्तकः गुह्यं वज्रतनु पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गे हृदयं च महाबलः वक्षो बालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमांश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमताम्बरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्तृप्रवरो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो ध्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीराम भक्तप्रवरः पातु सर्वकलेवरं मामग्नि पातु सर्वज्ञा पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा ब्रह्मादिदेवता दत्तवरः पातु निरन्तरम् य इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरोहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम राम वानने पादौ वायुसुतः पातु रामदूतस्तदङ्गुली गुल्फौ हरीश्वर पातु जङ्घे चार्णवलङ्घनः जानुनि मारुति पातु पात्वसुरान्तकः गुह्यं वज्रतनु पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गे हृदयं च महाबलः वक्षो बालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमांश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमताम्बरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्तृप्रवरो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो ध्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीराम भक्तप्रवरः पातु सर्वकलेवरं मामग्नि पातु सर्वज्ञा पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा ब्रह्मादिदेवता दत्तवरः पातु निरन्तरम्
य इदं कवचं नित्यं पठेत् च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरोहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम राम वानने पादौ वायुसुतः पातु रामदूतस्तदङ्गुली गुल्फौ हरीश्वर पातु जङ्घे चालवलङ्घनः जानुनि मारुतिः पातु पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेः हृदयं च महाबलः वक्षो बालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमांश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमताम्बरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्तृप्रवरो नेत्रे देवगणस्तुतः ब्रह्मास्त्र सन्मानकरो ध्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीराम भक्तप्रवरः पातु सर्वकलेवरम् मामग्नि पातु सर्वज्ञा पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा ब्रह्मादिदेवता दत्तवरः पातु निरन्तरम् य इदं कवचं नित्यं पठेत् च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि उद्यदादित्यसङ्काशम् उदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरोहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम राम वानने पादौ वायुसुतः पातु रामदूतस्तदङ्गुली गुल्फौ हरीश्वर पातु जङ्घे चालवलङ्घनः जानुनि मारुतिः
पात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेहि हृदयं च महाबलः वक्षो बालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्षजयी पातु हनुमांश्च तदङ्गुलीः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धो मतिमताम्बरः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्तृप्रवरो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो ध्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकी शोकनाशनः श्रीरामभक्तप्रवरः पातु सर्वकलेवरं मामग्नि पातु सर्वज्ञा पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्ध्ययो पातु सर्वदा ब्रह्मादिदेवता दत्तवरः पातु निरन्तरम् य इदं कवचं नित्यं पठेच्च शृणुयान्नरः दीर्घमायुर्वाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीयमहामानुप्रभाव इति श्रीहनुमत्कवचस्तु।